श्रीगणेशदिव्यदुर्गास्तोत्रम्। श्रीकृष्ण उवाच। वद शिव महानाथ पार्वती रमणेश्वर, दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच। शृणु कृष्ण प्रवक्ष्यामि गृह्णागुह्यतरं महत्, गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयां किमीश्वर, दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच। हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच। शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं, सङ्ग्रामे च श्मशाने च अरण्ये चोरसङ्कटे, नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हेरम्बः आग्रेयामाग्रितेजसा, यां यां लम्बोदरो रक्षेत् नैऋत्यां पार्वतीसुतः। प्रतीक्षां वक्रतुण्डश्च वायां यां वरद प्रभुः, गणेशः पातु औदीच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेद्रं वर्णो यद्दस्तात् पापनाशनः, एवं दशदिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः, कोटिजन्मकृतं पापम् एकवृत्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं, ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागमसहस्राणि सुरापानशतानि च तत्क्षणात्तानि नश्यन्ति गणेशतीर्थवन्दतां। नैवेद्यं भक्ततुण्डस्य नरो भुक्ते तु भक्तितः, राज्यदानसहस्राणि तेषां फलम् आप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः, शाकिनी डाकिनी भूतप्रेत वेतालराक्षसाः, ब्रह्मराक्षसकूष्माण्डः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गहेरम्बमालिकेत्, करमूले द्रुतं येन करस्ताः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः, कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च, गजदानसहस्रं च गणेशस्तवनात् फलम्। इति श्रीपद्मपुराणे गणेशदिव्यदुर्गस्तोत्रं सम्पूर्णम्।